श्रीहरये नमः श्रीहरये नमः गोपिका जीवनस्मरणं गोविन्दा गोविन्दा दशकं 94 तत्त्वज्ञान उत्पत्तिः शुद्धा निष्कामधर्मैः प्रवरगुरुगिरा तत्स्वरूपं परं ते शुद्धं देहेन्द्रियादिव्यवगतमखिल व्याप्तमावेदयन्ते नानात्व स्थौल्यकार्ष्यादितु गुणजवपुः सङ्गतोऽध्यासितं ते वह्नेर्दारुप्रभेदेष्विव महदणुदा दीप्तता शान्ततादी आचार्याख्याधरस्थारणि समनुमिळत् शिष्यरूपोत्तरारण्यावेदोद्भासितेन स्फुटतरपरिबोधाग्निना दह्यमाने कर्मालीवासना तत्कृत तनुभुवनभ्रान्तिकान्तारपूरे दाह्याभावेन विद्याशिखिनि च विरते त्वन्मयी खल्ववस्था एवं त्वत्प्राप्तितोऽन्यो न हि खलु निखिलक्लेशहानेरुपायः नैकान्तात्यन्तिकास्ते कृषिवदगदषाड्गुण्य षट्कर्मयोगाः दुर्वैकल्यैरकल्या अपि निगमपथाः तत्फलान्यप्यवाप्ताः मत्तास्त्वां विस्मरन्तः प्रसजति पतने यान्त्यनन्दान् विषादान् त्वल्लोकादन्यलोकः क्वनु भयरहितो यत्परार्धद्वयान्ते त्वद्भीतः सत्यलोकेऽपि न सुखवसतिः पद्मभूः पद्मनाभ एवं भावे त्वधर्मार्जितबहुतमसां का कथा नारकाणां तन्मे त्वं छिन्धिबन्धं वरद कृपणबन्धो कृपापूरसिन्धो याथात्यात् त्वन्मयस्यैव हि मम न विभो वस्तुतो बन्धमोक्षौ माया विद्यातनुभ्यां तव तु विरचितौ स्वप्नबोधोपमौ तौ बद्धे जीवद्विमुक्तिं गदवति च भिदा तावती तावदेको भुङ्क्ते देहद्रुमस्थो विषयफलरसान्नापरो निर्व्यथात्मा जीवन्मुक्तत्वमेवं विधमिति वचसा किं फलं दूरदूरे तन्नामा शुद्धबुद्धेः न च लघुमनसः शोधनं भक्तितोऽन्यत् तन्मे विष्णो कृषिष्ठाः त्वयि कृतसकलप्रार्पणं भक्तिभारं येन स्यां मंशु किञ्चित् गुरुवचनमिलत् त्वत्प्रबोधस्त्वदात्मा शब्दब्रह्मण्यपीह प्रयतितमनसः त्वां न जानन्ति केचित् कष्टं वन्ध्यश्रमास्ते चिरतरमिह गां बिभ्रते निष्प्रसूतिं यस्यां विश्वाभिरामाः सकलमलहराः दिव्यलीलावताराः सच्चित् सान्द्रं च रूपं तव न निगदितं तां न वाचं भ्रियासं यो यावान् यादृशो वा त्वमिति किमपि नैवावगच्छामि भूमन् एवं चानन्यभावः त्वदनुभजनमेवाद्रिये चैद्यवैरिन् त्वल्लिङ्गानां त्वदङ्घ्रिप्रियजनसदसां दर्शनस्पर्शनादिः भूयान्मे त्वत्प्रपूजा नतिनुति गुणकर्मानुकीर्त्यादरोऽपि यद्यल्लभ्येत तत्तत्तव समुपहृतं देव दासोऽस्मि तेऽहं त्वद्गेहोन्मार्जनाद्यं भवतु मम मुहुः कर्मनिर्मायमेव सूर्याग्निब्राह्मणात्मादिषु लसितचतुर्बाहुमाराधये त्वां त्वत्प्रेमार्द्रत्वरूपो
मम सततमभिष्यन्दतां भक्तियोगः ऐक्यं ते दानहोमव्रतनियमतपःसाङ्ख्ययोगैर्दुरापं त्वत्सङ्गेनैव गोप्यः किल सुकृतितमाः प्रापुरानन्दसान्द्रम् भक्तेष्वन्येषु भूयस्वपि बहुमनुषे भक्तिमेव त्वमासां तन्मे त्वद्भक्तिमेव दृढय हरगदान् कृष्ण वातालयेश तन्मे त्वद्भक्तिमेव दृढय हरगदान् कृष्ण वातालयेश सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः।